मुनित्रय प्रार्थना। येनाक्षर समाम्नायमधिगम्य महेश्वरा सूक्ष्मं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम नमः पाणिनिकाचार्याय पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। We will continue the Murthanya Adesha of Sakara with 8374 Sutra. Parescha iti Sutram. Parescha, that means Parishabdacha iti. Parehe iti Parishabdasya सप्तमी पंचमी एकवचनम् परिशब्दात् च इत्यर्थः। अत्र सूत्रे 73 सूत्रात् स्कन्देः इति अनुवर्तते, 71 सूत्रात् वा इति अनुवर्तते, सकारस्य सकारादेशः इति उपाधिकारसूत्रम्। So this means this sutra means the vrutti is like this. परिशब्दाच्च उत्तरस्य स्कन्देः धातोः सकारस्य मूर्धन्यादेशो भवति वा विकल्पेन इति. In the earlier sutra, we have explained what the skand iti dhatu. Skandir gatishoshanayoho vadigana atmanepadam skandate iti lat rupam. Etad sopadesha dhatu pathe sakarena eva adir bhavati asya dhatu. So udaharanam pari plus skanda paripurvaka skanda dhatu luk lakaraha prathama purusha ekavachana. Pari skanda iti परिस्कंद इति तस्मात् तास तास and लुटः प्रथमस्य डारौ रसः इति डा. So ditva the tear lopah takarah. Then here परिस्कंद तास डा इति स्थिते tear lope परिस्कंदता इति भवति. अत्र झरो झरि सवर्णे इति दकारस्य लोपः. परिस्कन्ता इति रूपं सकारस्य सकारे कृते प्रकृतसूत्रेण परिष्कन्ता इति रूपं भवति. पक्षान्तरे सकारस्य सकारः एव परिस्कन्ता. So another example, परिपूर्वक स्कन्द धातोः कुमुन् प्रत्ययः यथा पूर्वमेव परिष्कन्तुं पक्षान्तरे परिष्कन्तुं तव्यत् प्रत्यये परे परि प्लस स्कन्द प्लस तव्यत् परिष्कन्तव्यं सकारस्य सकारादेशः पक्षान्तरे परिष्कन्तव्यं. पूर्वसूत्रे एतद् अस्य सूत्रस्य अत्रैव योगः कर्तुं शक्यते. वेः स्कन्देः अनुष्ठायाम् इति सूत्रे परेश्च इति विपरेः इति वक्तुं शक्यते, किन्तु तद् न कृतं. कारणं किम् इत्युक्ते अनुष्ठायाम् इति पूर्वसूत्रात् अत्र न अनुवर्तेत. यथा न अनुवर्तेत तथा अत्र पुनः पुनर्योगकरणं कृतं सूत्रस्य.
नौ निष्ठायां किं भवति तदपि पश्येम। मूर्धन्यादेशः विकल्पेन भवति। परि प्लस स्कंद प्लस ता। दकार दकार दकारांत धातुः तकारः। रदाभ्यां नो रदाभ्यां निष्ठातो नः। रदाभ्यां निष्ठातो नः इति सूत्रेण निष्ठा तकारस्य नकारः धातोः दकारस्यापि नकारः। सो इट विल बी परि सकारस्य सकारे परिस्कन्न इति भवति। परिस्कन्नः इति। यदि सकारः कृतः रसाभ्यां नोनः समानपदे इति कारण इति सूत्रेण परिष्कन्नः इति रूपं भवति। सकारे कृते नकारस्य नकारः। सकारे कृते नकारस्य नकारः। सकार अकृतश्चेत् नकारस्य नकारः एव। Now we will go to the next sutram. 8375. परिस्कंदः प्राच्य भरतेषु। प्राच्य भरतेषु प्राच्य भारतीयानां व्याकरणवेतॄणाम् अभिप्राये इत्यर्थः। अत्र परिपूर्वक स्कंद धातोः तेषां मतेन परिस्कंदः इति मूर्धन्य अभावः निपात्यते इत्यर्थः। परिस्कंदः इति मूर्धन्यस्य अभावः निपात्यते प्राच्य भरतेषु प्रयोग विषयेषु। उदाहरणं परिस्कंद प्लस अच्छि कृत्प्रत्ययः। नंदिग्रहि पचादिभ्यो अच्छि इति सूत्रेण पचादिभ्यः अच्छि। परिस्कंद तस्मात् अच्छि। प्राच्य भरतेषु प्रयोगेषु मूर्धन्य अभावः निपात्यते। सो इट विल बी परिस्कंदः इत्येव। परिस्कंद प्लस आ परिस्कंदः। अत्र सकारस्य सकारत्वं न भवति तेषां मतेन। अन्यत्र तन्नाम अप्राच्य भारतीयानां व्याकरणवेतॄणाम् अभिप्राये सकारस्य सकारादेशो भवति परिस्कंदः। अथवा निपात कारणं निपातन निष्ठा तकारस्य लोपः अपि वक्तुं शक्यते। एतद् भरत इति ग्रहणं प्राच्यानां विशेषणं। Now we will go to the next sutram. Purati pulatyoh nir ni vibhyah. Va iti 71 सूत्रात् अनुवर्तते। सकारस्य सकारादेशः इति उपाधिकार सूत्रम्। अत्र संधि विभागः क्रियते। पुरति पुलति एतयोः धात्वोः इति पुरति स्फुलति इति द्वन्द्व समासं कृत्वा तस्मात् सप्तमी द्विवचनं कृतं। पुरति इति स्थिपा निर्देशः। पुलति इति धातोः स्थिपा निर्देशः। निस् नि वि इति उपसर्गत्रयम्। एतेभ्यः उपसर्गेभ्यः पूर्वस्य उत्तरस्य इति सूत्रस्य अर्थः। तो पुरति पुलति इति एतयोः धातोः सकारस्य पुरति स्फुलति इति सकारादि धातवः सकारस्य निस् नि वि इति एतेभ्यः उपसर्गेभ्यः उत्तरस्य विकल्पेन मूर्धन्यादेशो भवति इति वृत्तिः। उदाहरणं पश्यामः। पुर पुल संचलनार्थे धातुद्वयम्। उदादि पुरति इति स्फुर धातोः पुलति इति स्फुल धातोः परस्मैपदी
sopadeshau eva. The meanings are sanchalanam ityukte moving, or sometimes something strikes the mind suddenly. When you try to remember certain things, for some time you won't be able to remember it, get it back in memory. But after some time, suddenly it returns to your memory. That is the meaning here. So, purati, nissupurvaka purati. Atra nissu plus spur plus vikaranam sha plus ti. Nispratyayasya sakarasya pratyaya adesha pratyayoho iti sakaraha. Prakuta sutrena spurrityasya sakarasya sakaraha. So this will become nishruspurati iti sakaradvayam tatra vartate. Adhava pakshantare sakarasya sakarai eva sthite निस्फुरति इति सकारद्वयस्य प्रयोगः एकत्र, सकारद्वयस्य प्रयोगः एकत्र. With the second upasarga, that is ni plus spurati iti sthite, atra ni iti atra upasarga nimittat ikarah vartate, tasmat prakuta sutrena sakarasya sakarasya sakarah. So nishpurati iti rupam bhavati, pachantare sakarasya sakarah eva nishpurati iti rupam bhavati. Then the third upasarga we have to consider it from the sutra is v. V plus spura iti sthite, v plus spurati iti sthite, sakarasya sakare vispurati. पक्षांतरे सकारस्य सकारादि सकारः एव आदेशे विस्फुरति. एवमेव we can take up स्फुलति also. निष्फुलति सकारद्वयं, निस्फुलति सकारद्वयं, निस्फुलति निस्फुलति. वि इत्यस्मात् विस्फुलति Pachyantare vispulati. Now we will go to the next sutra. Vehe skabnater nityam. Sakarasya sakaradeshaha iti upadhikara sutram. Vehe ityukte vi iti upasargad anantarasya ityartha. Vehe uttarasya vi अस्मात् उत्तरस्य स्कब्नातेः धातोः सकारस्य नित्यं मूर्धन्यादेशो भवति. Because in the previous sutras, 3 or 4 sutras, vikalpena va iti anuvartitam iti krutva tad nivarayutum atra nityam iti uchyate. So ve uttarasya skabnatehe sakarasya nityam मूर्धन्यादेशो भवति. अत्र स्कब्नाति इति श्नाविकरणेन स्कम्भि धातोः निर्देशः. अत्र स्कम्भि इति सौत्रो धातुः प्रतिबन्धे इत्यर्थे. वादिगणः आत्मनेपदं स्कम्भते इति रूपं भवति. सौत्रे स्कब्नोति स्कब्नाति इति स्नुविकरणं अथवा स्नाविकरणम् अत्र उक्तम्. स्तम्भु स्तुम्भु स्तम्भु स्कुम्भु कुम्भ्यः स्नुश्च इति सूत्रेण उदाहरणम् उच्यते. विपूर्वकस्यैव उदाहरणं भवति. Only that upasarga has been named in the sutra. So vi plus skabnati iti sthite sakarasya sakare nityam bhavati puttvatvat viskabnati iti latlakare prathama purusha ekavachanam. Vipurvaka luti prathama purusha ekavachanam. Vipurvaka
स्कम्भ धातोः लुटि प्रथम पुरुष एकवचने तास् प्लस् डा इत्वात केर्लोपः इडागम सहितः विस्कम्भिता इति रूपं भवति। तुमुन् प्रत्यये परे वि प्लस् स्कम्भ इति स्थिते इडागम सहित तुमुन् प्रत्यये विस्कम्भितुं सर्वत्र सकारादेशः सकारस्य तव्यत् प्रत्यये इडागम सहित तव्यत् प्रत्यये विस्कम्भितव्यम् इति रूपं भवति। So now we will go to the next sutra. 8378. Inah Sridhvam Lung Litam O Angat Mudhanyaha iti upadhikara yatra anuvartate. Then here Inah is yuktam. Ina iti pratyahara. द्वितीय नकारेण प्रत्याहारः इ उ रु लु ए ओ ऐ औ आ या वा र ल तावत् पर्यन्तं भवति इन् प्रत्याहारः। तो इन् प्रत्यय अत्र इन् प्रत्याहारस्थ अक्षराणाम् अन्त धातुभ्यः इति अत्र अर्थः। Sridhvam. What is it? Sridhvam? It is the combination of two pratyayas. That is, Siyut iti Atmanepadisu ling lakare Siyut iti pratyay agamaha. Tasmat madhyama purusha eka vachane Dvam iti adi pratyayah. So, the combination of that Siyut plus Dvam अत्र तकारस्य इत्वं सीयु प्लस् द्वं भवति। पूर्वं इणः इति उक्तत्वात् तद् इकारात् परं इकारात् वा उकारात् परस्य अत्र सी इति सः सकारः वर्तते अस्य इडागम सहिते कृते शी इति भवति। देन् सीयु प्लस् द्वम् इति शीय ध्वं भवति। लोपो व्योर्वदि इति यकारस्य लोपः। Then the combination of this siyut and dvam will be shidvam. So that shidvam is referred here. The combination of two pratyayas, shidvam with idagama sahita, that is referred here. Then the lung and lit, you know, lung lakara, lit lakara. O angat ituktam. Angat parasya dhakarasya. This dhakara is nothing but the first letter in the dvam. So angat parasya dhakarasya murdhanyadesho bhavati ichartha. What is dhakarasya murdhanyaha? Murdhanyaha, it is the place of the occurrence of the letter. Rutu rashanam murdhaha. इति ऋतुरसाणां मूर्धा इति उक्तम् अक्षरस्थानानां मुखस्थानं। तो टवर्गस्य अत्र धकारस्य समानान्तरस्य टवर्गस्य स्वीकरणीयम्। So this means that धकारस्य मूर्धन्यादेशः इत्युक्ते सति को अर्थः धकारस्य ढकारः इत्यर्थः। So the vritti will run like this. Inantadangat. The most important is the angam must be inantam. Inantadangat uttaresham Sridhvam lung litam yo dhakaraha tasya murdhanyadeshaha bhavati ichartha. Now we have to take up inantad anga. So the dhatu will be taken up with e or u. For example, we will take ukaraha. Shunga gatau iti dhatu. Shunga chakara yakara ukara. Nga iti, this is nothing but to indicate atmanepadam iti.
चुङ् गतौ इति धातुः वादिगणस्थः आत्मनेपदं च्यवते इति तस्य लट् रूपं भवति. इट मीन्स falls down or to go down इत्यर्थः. तस्मात् धातोः आसिसि लिङि सियुडागमः. मध्यमपुरुष बहुवचनं द्वम्. अत्र चुङ् इति एकाचः उपदेशे अनुदात्तात् इति 7 to 10 सूत्रेण एतद् इट् निषेधः. च्यु प्लस् सीयुट् प्लस् द्वम् इति स्थिते दिस् इस् नथिङ्ग् बट् आसीर्लिङ्गि मध्यमपुरुष बहुवचनं. च्यु प्लस् सीयुट् प्लस् द्वम्. अत्र सार्वधातुक आर्धधातुकयोः इति उकारान्त धातोः गुणः भवति. इट् बिकम्स् च्यो. च्यो सीयुट् द्वम्. अत्र च्यो अनन्तरं सीयुट् इति आदेशप्रत्यययोः इति अत्र प्रत्यय सकारः इति कृत्वा सकारस्य षत्वं भवति. 8359 we already studied it. So चोषीय सुध्वम् इति भवति. लोपोऽव्योर्वलि 6166 चोषीध्वम्. अत्र चोषीध्वम् इति चूध श्रीध्व इति काम्बिनेशन् ऑफ टू प्रत्ययास्. चोषीध्वम् प्रकृतसूत्रेण अत्र ध्वम् इत्यस्य धकारस्य मूर्धन्यादेशः धकारः. So this becomes चोषीध्वम् इति रूपं भवति. Then the second dhatu is क्लुङ् गतौ. वादि धातुः आत्मनेपदं प्लवते इति रूपं भवति. स्विम्मिंग इत्यर्थः. अस्मात् आसीर्लिङ्ग यथा पूर्वम् आसीर्लिङ्गि मध्यमपुरुष बहुवचनं. प्लु प्लस् सीयुट् प्लस् द्वम्. गुणः प्लो. सकारस्य आदेश प्रत्यययोः इति सकारः. प्लोषीय प्लस् द्वम्. लोपोऽव्योर्वलि प्लो प्लोषीध्वम् इति भवति. अंगादनन्तरं श्रीध्वम् इति वर्तते. प्लो इति अंगं तस्मादनन्तरं श्रीध्वं वर्तते. तेन धकारस्य मूर्धन्यादेशे कृते प्लोषीध्वम् इति रूपं भवति. देन् वी विल टेक अप लुङ् लकार. लुङ् लकारस्य उदाहरणम्. लुङ् लकारः अडागमः च्यु धातुः. तस्मात् सिचि चिलेः सिचि मध्यमपुरुष बहुवचनं ध्वम्. देन् अत्र सिच् इत्यस्य इण् निषेधः पूर्वसूत्रात्. एकाचः उपदेशे अनुदात्तात् इति सूत्रात् इण् निषेधः. देन् दिस् विल् बिकम् गुणः. च्यु इत्यस्य गुणः अच्यो स ध्वम्. अत्र थिच इति 8 to 25 सूत्रेण सिचः सकारस्य लोपः. सो दिस् बिकम्स् अच्योध्वम्. प्रकृतसूत्रेण धकारस्य ढकारादेशः अच्योध्वम् इति रूपं भवति. देन् क्लू धातोरपि उदाहरणं स्वीकुर्मः. लुङ् लकारे अट् क्लू सिच् एण्ड् ध्वम्. यथा पूर्वं लुङ् लकारे मध्यमपुरुषे द्विवचन रूपम्. क्लू इत्यस्य गुणः अप्लो. अप्लो इति अंगं स ध्वम्. अत्र धिच इति सकारलोपः अप्लोध्वम् इति रूपं भवति. धकारस्य ढकारे कृते प्रकृतसूत्रेण अप्लोड्वम् इति रूपं भवति.
Then the last one remaining is lit lakara. Kru karane atmanepadam svikurmah. Lit. Asmadapi madhyama purusha bahuvachana. Because we want dvam. So here, kru, sru, gru, vru, tu, tru, sru, shruvo, liti. Iti 7 to 13 sutrena atra api it nisedaha. So kru plus dvam iti prathama rupam. Dvitvam kru kru dvam. Atra hita atmanepadanam te re iti dvam ityasya te he am ityasya lope kute ve bhavati. So kru kru plus dve अभ्यास कार्याणि भवन्ति उरत् उकारस्य अकारः प्रपरत्वं कर् भवति and then कुहोश्चुः अकारस्य चकारः चर् भवति अलादिशेषत्वं च. So the अभ्यास will become च. चक्रुद्वे इति रूपं भवति. प्रकृतसूत्रेण धकारस्य धकारादेशे कृते चक्रुड्वे इति रूपं भवति. Another rukaranta dhatu for lit. Vru, vru varane. Vru varane or vru samvarane. Atra tasmat lit. Atra api vru, vru plus dvam iti sthite. Atra abhyasa karyani vru ityasya urat var aladi shesha va. Va vru dve iti sthite prakuta sutrena dhakarasya dhakare krute vavru dve iti rupam bhavati. Atra vru samvarane vru varane iti both dhatus we can take here. Samvaranam nama choosing or varanam also same thing, choosing or liking each other. Then there are some pertinent questions regarding the sutra construction. इनको इति वर्तते सर्वेषु सूत्रेषु इनको इति वर्तमाने पुनर् इणः इति अत्र इण् ग्रहणं किमर्थं कृतम् इति प्रश्नः. अत्र कवर्ग निवृत्त्यर्थम् अत्र इण्को मध्ये कवर्गस्य निवृत्त्यर्थम् अत्र इणः इति उक्तम्. उदाहरणम् उच्यते यत्र कवर्गः भवति तस्मात् एतत् कार्यं धकारस्य धकारादेशो भवति इति प्रत्युदाहर्तव्यं भवति. पश्यामः पच पाके इति धातुः आत्मनेपदम् उभयपदमिति आत्मनेपदं स्वीकुर्मः. आसीर्लिङ् पच्च सीयुडागमः मध्यमपुरुष बहुवचनं त्वम्. अत्र पच्चि सीयुट् त्वम् इति स्थिते चोः कुः झलिपरे इति सूत्रेण अत्र पच् अनन्तरं चकारादनन्तरं सकारः वर्तते तद् झल्मध्ये वर्तते इति कृत्वा पच् इत्यस्य चकारस्य कुत्वं भवति. सो इट् बिकम्स् पक्. पक् प्लस् सीयु प्लस् त्वम्. अत्र ककारादनन्तरं सी इत्यत्र अत्र कुत्वे कृते कवर्गस्य इह निवृत्तत्वात् धकारस्य धकारादेशो भवति. किन्तु अत्र सकारस्य आदेशप्रत्यययोः इति सकारो भवति. सो इट् बिकम्स् पक्षीयध्वं लोपो व्योर्वदि पक्षीध्वम्. अत्र पक्षीध्वम् इति अत्र अंगात् अन्ते ककारः वर्तते इति कृत्वा अत्र धकारस्य ढकारादेशो न भवति. पक्षीध्वम् इत्येव भवति. अत्र शीध्वम् इति ककारात् अस्ति. अत्र ककारात् अस्ति इति तदकारः. Another dhatu of the same kind we can take. यज धातोः यज देव पूजायां यज सीयु ध्वम्. तथा पूर्वम् अत्र
लुङ् लकारस्य आसीर्लिङ् लकारस्य मध्यमपुरुष बहुवचनं यज् सीय द्वम्। अत्र यथा पूर्वं चोः कुः इति जकारस्य गकारः यग् भवति, अंगम यग् भवति। अत्र यग् प्लस सीय इति स्थिते हरिच इति गकारस्य ककारः यक् प्लस सीय ककारादनन्तरं सीय इति प्रत्यय सकारस्य सकारो भवति आदेश प्रत्यययोः इति। So this becomes यक्षीय प्लस ध्वम् यकारस्य लोपो व्योर्वरि लोपः यक्षीध्वम्। अत्रापि ककारादनन्तरं सी ध्वम् उक्तमिति कृत्वा अत्र ढकारस्य ढकारादेशो न भवति, पक्षीध्वम् इत्येव रूपं भवति। Then another question arises in the construction of the सूत्रम्। सीध्वं लुङ् लिटाम् इति किम्? इनः अन्तस्य अङ्गस्य ढकारस्य इनः इति अङ्गादान्तरस्य ढकारस्य ढकारो भवति लुङ् सीध्वम् इति शब्दे परे लुङ् परे लिटाम् परे इति उक्तत्वात् तद् अन्य प्रत्ययः भवति चेत् तत् कार्यं ढकारस्य ढकारादिषु न भवति इति प्रत्युदाहर्तव्यम्। अत्र we will take up the dhatu stu इति धातुः स्तुतौ एतद् उभयपदी पदादिः तस्मात् लोट् क्रियते। पदादित्वात् शपोर् लुक् स्तु लोट् मध्यमपुरुष बहुवचनं स्तु तस्मात् ध्वम् इति मध्यमपुरुष बहुवचन प्रत्ययः। अत्र बिकास् दिस् इस् लोट् तित आत्मनेपदानां ते रे इति ध्वम् इत्यस्य अम् इत्यस्य लोपे कृते इट् बिकम्स् अम् इत्यस्य लोपः न अम् इत्यस्य एत्वं कृते एत्वे कृते स्तुद्वे इति रूपं भवति। अत्र स्तुद्वे स्तु इति अङ्गम् अंगाद अनंतरम सीध्वं नास्ति लुङ् लकारः नास्ति लिट् लकारोऽपि नास्ति इति कृत्वा स्तुद्वे इति धकारस्य ढकारादेशो न भवति। एवमेव we can take another example with stu dhatu stu लङ् अडागमः स्तु मध्यमपुरुष द्विवचनं बहुवचनं ध्वम् अस्तुध्वम् अत्रापि धकारस्य ढकारादेशो न भवति बिकास् दि अङ्गम् इस् पिन्नन्तं नास्ति उकारान्तम् इति। देन् अनदर् क्वश्चन् अरैजस् हियर् अङ्गाद् इति वचनेन किं प्रयोजनम् इति। यद् अङ्गादनन्तरस्य सीध्वं लुङ् लिट् यदि न सन्ति तत्र एतत् कार्यं दट् मीन्स् ढकारस्य ढकारादेशः न भवति इति प्रत्युदाहर्तव्यं भवति। We will take up विसृ इति धातुः। तत्र लृ इति इत् विश्र इति धातोः निजरूपं। So this is सकारान्त धातुः। So अंगात् अंगस्य अन्ते सकारः वर्तते। विसृ व्याप्तौ जुहोत्यादि धातुः उभयपदी वेवेष्टि वेविष्टे इति रूपं भवति। अत्र विद्यादि लिङ्ग् स्वीक्रियते प्रत्युदाहरणं। विश्व इति अङ्गं तस्मात् सीयुट् तस्मात् शपोः स्लुः। सो स्लौच् स्लौ इति 6-1-10 सूत्रेण द्वित्वं भवति। निजां त्रयाणां 7-4-75 सूत्रेण अभ्यासस्य गुणः भवति। सो विश्व विल बिकम आफ्टर फलादिशेषत्वं we will become ve. So abhyasa will become ve because of guna. Ve vish plus siy plus dvam.
अत्र सलोपो अनन्त्यस्य इति सकार लोपः भवति। सो वे विष ईय इति भवति। सो वे विषीय प्लस ध्वम लोपो व्योर्वरि वे विषीध्वम इति रूपं भवति। अत्र श्रीध्वम इति धातु सकारस्य ईध्व शब्दस्य च समुदायः, न तु श्रीध्वम शब्दः। This Shridhvam contains Sakara of the Angam and also Idhvam. So this is not actually the Shridhvam mentioned in the original sutra. So Innantad Uttaraha Shridhvam Shabdaha Innantad Uttaraha Nasti. Tena अत्र धकारस्य ढकारादेशो न भवति। तथा हि वे विष इत्यस्य अंगसंज्ञा अत्र, न तु वे वि इति एतावत् मात्रस्य सकारान्त पूर्वभागस्य। यदि वे वि इति एव अंगत्वेन स्वीकृतं चेत् इणन्तः अंगः भवति, किन्तु अत्र वस्तुतः वे विष इति अत्र अंगम, सो सकारान्तः न तु इणन्तः। तेन अत्र धकारस्य ढकारादेशो न भवति। सो इट विल बी वे विषीध्वम इति रूपं परिपूर्वकस्य विष धातोः परिवे विषीध्वम इति रूपं भवति। देन वी विल गो टू द नेक्स्ट सूत्र विभाषा इटः इणः शीध्वं लुंग लिटाम धो अंगात् इति सर्वम् अत्र अनुवर्तते। The only difference is अत्र शीध्वं लुंग लिट् इति अंगादनन्तरं यद् वर्तते तद् इडागम सहितं भवति, तदेव अत्र भेदः। So here let us do some sandhi vibhaga to have a clear understanding of the sutra. Vibhasa itaha. That means itaha uttarasya शीध्वं लुंग लिटाम धो this sarvam anuvartate. So here the vrutti will be like this. Inaha parasmat itaha uttaresham शीध्वं लुंग लिटाम यो धकारः तस्य मूर्धन्यादेशो भवति विभाषा। मूर्धन्यादेशो भवति विभाषा। So सकारस्य धकारस्य धकारे वा धकारो एव वा अथवा धकारस्य ढकारो वा। We will take up the examples of इणः धातु एव लू छेदने क्रियादिगणः उभयपदी लुनाति लुनीते इति रूपाणि भवन्ति। तस्मात् आशिष्टि लिंग लू प्लस इडागम सहित सीय, तस्मात् मध्यम पुरुष बहुवचनं ध्वम। गुणः लू बिकम्स लो, लो तदनन्तरम् इकारः वर्तते इड संबंधी, तेन इकारेण अवादेशः। So it becomes लवि, लवि सीय ध्वम। अत्र प्रकृत सूत्रे आदेश प्रत्ययोः इति सूत्रेण इकारादनन्तरं प्रत्यय सकारस्य सकारः लविषीय ध्वम लोपो व्योर्वदि लविषीध्वम इति रूपं भवति। अत्र धकारस्य आदेश अभावे मूर्धन्यादेश अभावे लविषीध्वम इति भवति। पक्षान्तरे मूर्धन्यादेश भावे धकारः भवति लविषीढुवम इति रूपं भवति। Another धातु ऊकारान्त धातुः we can take for उदाहरणं पून् पवने क्रियादिगणः उभयपदी पुनाति पुनीते इति रूपं भवति। तस्मात् आशिष्टि लिंग मध्यम पुरुष बहुवचनं
पूर्ववत् प्रक्रिया भवति पूं प्लस इडागम सहित सीय प्लस द्वम् पू प्लस इ इति स्थिते पू इत्यस्य गुणः अवादेशः पवि भवति तस्मात् आदेश प्रत्ययोः इति सकारस्य सकारः पविशीय द्वम् लोपो व्योर्वलि यकार लोपः पविशीध्वम् इति रूपं भवति पक्षान्तरे धकारस्य ढकारे कृते पविशीड्वम् इति रूपं भवति then we have taken up the examples of Sridhvam and then we will take the example of Lung Lakara of the same dhatus. Lu, Lung, Machyama Purusha Bahuvachana. Adagamaha, Lu, Idagama Sahita Sich, Sleh Sich, Machyama Purusha Dvivachanam Dvam. Gunaha, Lo, Avadeshaha, Lavis. Adagama, A, Lavis. अत्र आदेश प्रत्ययोः इति सकारस्य सकारः अलविस् प्रस्तुतम् अत्र ह्रस्वादङ्गात् इति 8-27 सूत्रेण सिचः सकारस्य लोपः so this will become अलविद्वम् अत्र अलविद्वम् इति स्थिते धकारस्य ढकारे कृते अलविड्वम् पक्षान्तरे धकारस्य धकारः एव अलविद्वम् इति रूपं भवति then we will take the example of lit also lu plus lit मध्यम पुरुष द्विवचनम बहुवचनम द्वित्वम लू लू इट् द्वम् अभ्यास कार्याणि ह्रस्वः इति अभ्यासस्य ह्रस्वः लू इति भवति then धातु is लू तस्मात् इडा इट् भवति अचिस्नु धातु भुवां योः इयं उवङ्गौ इति ऊकारस्य उवङ्गादेशो भवति so lu will become luv luv plus I plus luv plus I plus dvam then raswa luv idvam teve लुलुविद्वे अत्र धकारस्य धकारे कृते लुलुविद्वे अत्रापि इडागमः लिटः एव सो इद्ध्वम् इति कृतम् अत्र then another question is इणः इत्युक्तं तस्य किं प्रयोजनम् इणः उत्तरस्य अङ्गादेव धकारस्य मूर्धन्यादेशो भवति न तु अन्यस्य इति प्रत्युदाहर्तव्यम् we will take up in भिन्न अन्त धातुः आत्मनेपदी धातुः आस उपवेशने सकारान्तः उपवेशनार्थे अदादिगणः आत्मनेपदम् आस्ते इति रूपं भवति अत्र सिट्टिंग इत्यर्थः आस तस्मात् लिंग सीयुटागमः मध्यम पुरुष बहुवचनम आस इडागम सहित सीय प्लस द्वम् अत्र इडागमः इणः परः नास्ति अपितु सकारात् परस्य अस्ति इति कृत्वा तेन धकारस्य धकार आदेशो न भवति आस प्लस इसीय प्लस द्वम् इति स्थिते लोपो व्योर्वलि आसिषीद्वम् इति रूपं भवति another question has been rising here how इह अस्य सूत्रस्य प्रवर्तने उपदिधीयद्वे इति कथं भवति इति प्रश्नः उपपूर्वक दीङ् क्षये इति धातोः प्रक्रियां वदामः दीङ् क्षये दिवादिगणः आत्मनेपदं दीयते तस्मात् लिट् मध्यमपुरुषे बहुवचनं स्वीकुर्मः अत्र क्रादिनियमात् इडागमः भवति तो अत्र दी दी
द्वम् इति स्थिते दीङो युड अचि निति इति 6463 सूत्रेण युडागमो भवति यकार आगमः अत्र अभ्यासस्य ह्रस्वः दी विल बिकम दी धातुः दी तस्मात् युडागमः दीय तस्मात् इट् तस्मात् ध्वम् ते रे ध्वम् बिकम्स द्वे उपपूर्वात् अस्य रूपम् उपदिदीय प्लस इद्वे इति रूपं भवति अत्र उपदिदीयद्वे इति रूपविषये केचिद् आहुः इण्णन्ताद् अङ्गात् उत्तरस्य इटः आनन्तर्यं युटा व्यवहितम् इति अत्र तत्वेन न भवितव्यम् इति केषाञ्चन व्याकरणवेतॄणाम् अभिप्रायः. What is the meaning that angat uttarasya? This is angam means upadidiya didi iti angam. Angam tu inantah eva. Then atra ikarat purvam yakara vyavadhanam vartate because of budagama. So युटा व्यवहितमिति अत्र ढत्वेन न भवितव्यमिति केषाञ्चन अभिप्रायः. अपरेषाम् आलोचनं एतद्विधं भवति. अङ्गात् इति निवृत्तमत्र इणः इति अनुवर्तते. ततश्च यकारादेव इणः परो अनन्तरः इट्टिति पक्षे भवितव्यम्. एवम् अत्र अंगात् इति निवृत्तमिति कृत्वा इणः इति अनुवर्तते. अंगात् इति निवृत्तं ततश्च यकारादेव इणः परो अनन्तरः इति पक्षे भवितव्यमेव मूर्धन्येन. हकारस्य मूर्धन्यादेशः भवितव्यमेव इति केचन वदन्ति. अत्र व्याकरणविदुषाम् अभिप्राय भिन्नत्वेन तत्वेन न भवितव्यम् इत्येवम् आश्रित्य तदेव अभिप्रायम् आश्रित्य उपदिधीयद्वे इति हकारमेव अत्र उदाह्रियते. Now we will go to the next sutra 8380. समासे अंगुलेः संगः. हकारस्य सत्वमिति उपाधिकार सूत्रम्. संधि विभागं कुर्मः. समासे इति सप्तमी एकवचनं. समास विषये इत्यर्थः. अंगुलेः एतत् पंचमी. अंगुलि शब्दात् पंचमी अंगुलि शब्दात् उत्तरस्य इति अर्थो भवति. संगः संगः इति षष्ठी एकवचनं. संग शब्दस्य षष्ठी अत्र प्रथमा कृता षष्ठी कृते सकारस्य सकारो भवति. That means संग इति शब्दस्य. What is the meaning of संग शब्दः? संग means परिष्वंग इत्यर्थः. That means touching इत्यर्थः. Touching or clubbing itself with इत्यर्थः. So संग इति शब्दस्य सकारस्य अंगुलेः उत्तरस्य मूर्धन्यादेशो भवति समासे. समासः एवं भवितव्यम्. अंगुलि शब्दः पूर्वपदं वर्तेत. संग शब्दः उत्तरपदं वर्तेत. So then this becomes samasa. अत्र सकारस्य सकारः. संग इति शब्दस्य सकारस्य सकारः अंगुलि संगः इति भवति. अंगुलि संगः इत्युक्ते the touch by fingers इत्यर्थः. अत्र वाक्योदाहरणं कृतम्. अंगुलि संगा यवागुः. यवागुः means porridge. The porridge which is touched with the fingers. अंगुलि संगः गाः सदा
साधयति इति वाक्योदाहरणम्। अंगुलिसंगः गाः साधयति. Sadayati means makes it move. Angulisangah, the touch with fingers makes the oxen move further. The person who is driving a ox cart, when he touches the oxen with his fingers, then automatically they move. It is the symbol for them to move further. So, Anguli Sangaha iti atra, Sangha iti sakarasya sakarakritaha because of samasa. This is particularly very important because Sat Padadyoho iti coming 109 sutrat Padadau Stitasya Sakarasya Murdhanyadesha Murdhanyadesha Pradishedha Kritaha. Asya Sutrasya Prakuta Sutrasya Arambha Tasya Pradishedhasya Nirakaranartha. Because it is a Sangha is the Shabda, Sangha iti Shabda, Pada Adyav Bhavati, Padadau Sakaraha Vartate Atra, Yadyapi Padadau Sakaraha Vartate, Samase Krute Sakarasya Sakaradesho Bhavati. Iti Atra Disha Pratishedham Nivarayatum Asya Sutrasya Prasanga Kritaha. Then Samase iti Kimartham Uktam, Yadi Samasaha Nabhavati, Tasya Sangha Shabdasya Sakarade Sakarasya Satvam Nabhavati iti Pratyudahartavyam Bhavati. Angulehe Sangaha Pasya Atra Samasaha Nakrutaha. Anguli Shabda Sangha Shabdayoho Samasaha Nakrutaha. Angulehe Sangam Pasya. That means the touch of the fingers, please observe the touch of the fingers. So here, because this is not Samasa, Sakarasya Satvam Nakrutam. Then another Sutram 81. 8381. Bhiroho Sthanam. Atra Samase iti anvartate. Sakarasya Satvam ityapi anvartate. Bhiroho Sthanam. Atra Bhiru Shabdat Sashti Ekavachanam. Bhiroho iti. Atra Bhiru means power. Adhiraha ityartha. Atra Sthanam. Sthana Shabdasya Sakarasya Bhiru Shabdat Uttarasya Murdhanyadesho Bhavati iti Vrutti Samase. Bhiru plus Sthana. If you make them Samasa, then Sthana Shabdasya Sakarasya Satvam Bhavati. Udaharanam Bhiroho Sthanam iti vigrahe Sashti Samasaha Bhiru Sthanam iti. Atra Sakarasya Sakare Kute Bhiru Sthanam iti Rupam Bhavati. Sakarasya Sakaraha Anantaram Stutvam Bhiru Sthanam, the place of a coward iti Samasaha. Samase icheva bhavati etat karya. Bhiroho Sthanam Pasya iti vakye yatra Bhiru and Sthana are not combined in a Samasa, the Sakarasya Satvam Nabhavati. Because a combination into a Samasa is not compulsory. Sarva Samasa Shastram Vibhasha Shastram eva. Then another Sutram we will take. 8382. Agne tu tut stoma soma. Agne tut stoma soma. Samase murdhanyaha iti anvartate. Atra Samasaha Karaniyaha with Agni Shabda. Agni Shabda could be the Purva Padam and Stut iti Uttarapadam, Athava Stoma iti Uttarapadam, Soma iti Uttarapadam. Stut, Soma, Soma iti Uttarapadani, Agni iti Purvapadam. So,
अग्नेः उत्तरस्य स्तुत् स्तोम सोम इति एतेषां सकारस्य मूर्धन्यादेशो भवति समासे। उदाहरणम् अग्निशब्दे उपपदे स्तौतेः क्विप् प्रत्ययः अग्नि प्लस स्तु। Stauti means he makes he praises, he worships ityartha. Agnim stauti ityarthe agni पूर्वपदम उपपदम स्तु इति धातुः तस्मात् पिप् प्रत्ययः पिप् सर्वलोपि, so it becomes अग्निस्तु। ह्रस्वस्य पिति कृति तुक् इति 6171 सूत्रेण तुगागमो भवति अग्निस्तुत् इति रूपं भवति। सो अग्निस्तुत् इति उपपद समासः, सो सकारस्य सकारे कृते अग्निस्तुत् इति भवति, the worshipper of fire इत्यर्थः। then स्तोम इति शब्दः, स्तोम इति शब्दः तु धातोः मन् प्रत्ययेन उत्पाद्यते। अर्तिस्तु सु ह सु ध्रु छि भायावा पदि यक्षि निभ्यो मन् इति उणादि सूत्रेण अत्र मन् इति उणादि प्रत्ययः, अग्नि इति पूर्वपदं, स्तोम इति उत्तरपदं। स्तोम मीन्स अत्र मन् प्रत्यये कृते स्तोम मीन्स यज्ञ, sacrifice, or a hymn sung in the yajna, or an oblation, ahuti. So agni stoma iti samase sthite sakarasya sakare krute agni stomaha iti rupam bhavati. Then the third word uttarapadam soma. Soma iti shabdah gunotehe dhatoh man pratyaya uparyukta unadi pratyayena. So what is the meaning of soma? The juice of the soma plant, a beverage of the gods. Agnischa somascha iti dvandva samasa. Id agnehe soma varunayoh iti 6327 उत्तरपदे इति अनुवर्तते। अग्नि शब्दस्य ईत्वं भवति तेन अग्नि सोमः इति। सकारस्य सकारे कृते अग्नि सोमः इति रूपं भवति। अग्नेः दीर्घात् सोम शब्दस्य अत्र प्रयोगः इष्यते, तेन इह न भवति। अग्निसोमौ मानवकौ इति अत्र समासे न भवति। किमर्थं न भवति? अत्र अग्निः नाम ज्योतिः, सोम मीन्स लता विशेषः, अग्निसोमौ तिष्ठतः। एतच्च विभासे इतः विभाषा इतः इति 79 सूत्रात् विभाषग्रहण अनुवृत्तेः लभ्यते। एतत् व्यवस्थित विभाषा। तो एतत् कार्यमपि सूत्रे उक्तं कार्यमपि समासे इत्येव भवति। So when samasa is not कृतं, then it will not sakarasya tattvam न भवति। अग्नेः सोमः इति रूपं भवति वाक्ये। So with this, let us come to the end of the present lesson with Shanti mantra. Om Sahana Vavatu Sahanau Bhunaktu Sah Veeryam Karavavahai Tejasvinavadhitamastu Ma Vidvishavahai.